ീമീയം ദശക മുപ്പത്തെട്ട് ശ്രീകൃഷ്ണ അവത കൃഷ്ണ അതീഹരേ നമ ഗോപിക്കോവി ഗോവിന്ദ ആനന്ദ ഭഗവേവതേ പ്രാപത്തെ പ്രദീപ്തംഗരീയമാണേ കണാഗണ മണ്ഡല്യം ആവൃവതിരുചേലർഷ വേള ആശാ तरासु पयोदतो विवशेषु च सज्जनेषु नैषा करोदय विधौ निशिमध्यमायां क्लेशापखस्त्रिजगतां त्वमिका विरासेखि बाल्यस्पृशापि वपुषा ददुषा विभूतिः उद्यत्किरीटकटकाङ्गदहारभासा शङ्करिवारि जगद परिभाषितेन मेघासितेन परिलेसि सूती गे के विलासि लक्ष्मी कटाक्ष विमोक्ष भेदैः तन्मन्दिरस्य कलकं सकृताम लक्ष्मी उन्मार्जयन्निव वा विरेजित वासुदेव शौरिस्तु धीरमुनिमण्डलचेतसोऽपि दूरस्थितं वपुरुदीक्ष्य निजेक्षणाभ्याम् आनन्दबाष्पफलकोद्गमगद्गदार्द्रस्तुष्टाव ष्टिमकरन्दरसं भवन्तम् देव प्रसीद परपूरुषतापवल्ली निर्लूनदात्र समनेत्र कलाविलासिन् केदानपाकुरु कृपा गुरुभिक्कटाक्षैरित्यादि तेन मुदितेन चिरं नुतो बुको मात्रा च नेत्र सलिलास्त्रितगात्र वल्ल्या स्तोत्रैरभिष्टुतगुण करुणालयस्त्वम् प्राचीन जन्मयुगलं मातुर्गिरा ददितमानुषबालवेशम् त्वत्प्रेरितस्तदनुनन्दतनुजया ते व्यत्यासमारचयितुं स किशोरसूनुकु त्वां हस्तयोरदितचित्तविदार्यमार्यैः अम्बोरुकस्तकलकं स जाता तदा पशुपसद्मनियोगनिद्रा निद्रा, निद्रा विमुद्रितमता कृतपौरलोकम् त्वत्प्रेरणा किमिव द्वारै स्वयं व्यगटि सङ्घटितैः सुगाढम् शेषेण भूरिपणवरितवारिनाथ स्वैरम् प्रदर्शितपतु मणिदीपितेन त्वाम् धारयन् स खलु धन्यतमः प्रतस्ते सोऽयं त्वमीश ममनाशय रोगवेगान् श्रीहरये नमः गोपिका जीवनस्मरणं गोविन्द गोविन्दा